वदन्तु। ओम हरसिंहो महादेव विश्वेशामरवल्लभे शिवशंकर सर्वात्मन् नीलकंठ नमोस्तुते। दिव्यां भव्यां सुबोधां च शुद्धमर्थप्रदायिनीं जननीं बहुभाषाणां वन्दे गीर्वाणभारतीम्। अत्र सरलमानक संस्कृतं प्रति अनुवादः अस्य सत्रस्य विषयः वर्तते। वयं सर्वेपि जानीमः यत् भाषायाः रूपद्वयं भवति, प्रौढं सरलं चेति। लोकव्यवहारे सरलभाषा प्रवर्तते, ग्रन्थादिषु विद्वत्सु उभयमपि प्रवर्तते। तर्हि इदानीम् अस्माकम् उद्देश्यमस्ति जनं जनं प्रति संस्कृतम् इति। तदा एव संस्कृतभाषायाः सर्वव्यापित्वं भवितुमर्हति इति। प्रायः पूर्वकाले संस्कृत यतोहि तत्र यदिहास्ति तदन्यत्र यन्नेहास्ति न तत् क्वचित् इति भारते धर्मे अर्थे च कामे च मोक्षे च भरतर्षभा इति यः श्लोकः वर्तते तं श्लोकम् उद्दिश्य वयं सर्वदापि वदामः अस्यां संस्कृतभाषायां ज्ञानं विज्ञानं साहित्यं सर्वमपि निहितम् इति। परन्तु गच्छता कालेन विज्ञानस्य संवर्धनं यदा अभवत् नूतन विषयाः पूर्वं तु तथैव आसीत्, इदानीमपि तथा अस्ति, परन्तु अन्ये आवश्यकतानुसारं मनुष्यस्य विवेकः वर्तते इति कृत्वा धिषणा या बुद्धिः वर्तते तया बुद्ध्या नूतन आविष्कारान् सः कुर्वन्नेव भवति। तर्हि तदनुगुणं भाषायाः अपि विकासः अपेक्षितः भवति। तर्हि पूर्वकाले तत्र संस्कृतग्रन्थानां तत्तत् मातृभाषासु अथवा वैदेशिकभाषासु अनुवादः अधिकतया भवति स्म। इदानीं सा अपेक्षा समागता। तत्तत् भाषानिहितसाहित्यानामपि आङ्ग्लभाषायां वा भवतु भारतीय विभिन्न भाषासु यत् नूतन साहित्यं मौलिकं साहित्यं भवति, केवलं महत्त्वम् अस्ति, संस्कृतस्य महत्त्वम् अधिकं भवति, परन्तु इदं वक्तुं न शक्नुमः अन्यासु भारतीयभाषासु अथवा वैदेशिकभाषासु मौलिकं नास्ति किञ्चित् यत् उपयोगाय कल्पते इति तत् सर्वथा वक्तुं वयं न शक्नुमः। अतः तदनुगुणं तत्तद् भाषानिहितं साहित्यं वैज्ञानिकतत्त्वं यत्किञ्चित् भवति तस्य समानयनम् अस्माकं या भाषा भवति। संस्कृतभाषायाः वैशिष्ट्यमस्ति, भारतीयभाषाः सर्वाः सर्वत्र व्यापृताः न सन्ति, परन्तु एषा भाषा आसेतु हिमाचलं व्यापृता वर्तते इति। अपि च सर्वेषाम् अन्तरङ्गेषु महती प्रीतिः अपि वर्तते, परन्तु तत् सरलतया अस्ति, सर्वेषां योग्यमस्ति भाषितुं लिखितुं पठितुं श्रोतुम् इत्यादि अस्माभिः निरूपणीयम्। तर्हि ग्रन्थेषु विशिष्य गद्यग्रन्थेषु यथा वयं पठामः कक्षासु बाणभट्टविरचित कादम्बरी, पुनः शिवराजविजयः अम्बिकादत्तव्यासविरचित शिवराजविजयः, तत्र हृद्यानि वाक्यानि तत्र दृष्टिगोचराणि भवन्ति अस्माकम्।
परन्तु यत् सामान्यतया तत्त्वस्तरात् नाम अधः समागत्य तेषां वाक्यानां कथम् अनुवादः इति कदा वयं लघुप्रयासं कुर्मः। अत्र यानि वाक्यानि स्वीकृतानि तेषां वाक्यानाम् अधः विषयः तस्य अनुवादः अपि कृतः अस्ति, परन्तु स एव अन्तिमपरिष्कारः इति नास्ति। यतोहि अनुवादः किञ्चित् कौशलं भवति, काचित् कला भवति, काचित् प्रतिभा भवति इति वयं दिनत्रयात् शृणुमः। तर्हि अभ्यासः वारं वारम् अभ्यासः क्रियते चेत् तस्यापि परिनिष्ठितरूपम् अस्माकं पुरतः समागच्छति। सरलमेव रूपं भवति, परन्तु इदानीं किं भवति, प्रथमवारे इदानीं भवन्तः कुर्वन्तः सन्ति अनुवादं, तत्र किं भवति, आदौ यदा वयं लिखामः दीर्घवाक्यानि नाम बहूनि वाक्यानि लेखनीयानि भवन्ति। तान्येव वाक्यानि द्वितीयवारम् अवलोकयामः, कदाचित् एकस्य वाक्यस्य परिष्कारं कृत्वा तस्य वाक्यस्य न्यूनतां सम्पादयितुं शक्नुमः। एवं भवति। इतोपि चेत् किञ्चित् उत्तम पदयोजनम् अपि कर्तुं शक्नुमः, परन्तु सरलमानकसंस्कृते तथा अस्माकं नाम किम् अस्ति, स्वातन्त्र्यं नास्ति, परन्तु तत्रापि संस्कृतं बहु विस्तृतम् अस्ति इति कृत्वा दारिद्र्यं तु नास्त्येव। सरलमानकसंस्कृते लेखनेपि किमपि दारिद्र्यं नास्ति। तथा चेत् संस्कृतभारत्याः कियन्तः ग्रन्थाः वयं पश्यामः, आश्चर्यं भवति। ये व्याकरणं न जानन्ति, ये च संस्कृतं न जानन्ति, ते सर्वेपि तान् ग्रन्थान् नाम सम्यक् अधीत्य तत्र वैदुष्यं प्राप्नुवन्ति। ते न लघुसिद्धान्तकौमुदीं पठन्ति, न सिद्धान्तकौमुदीं पठन्ति, परन्तु तत्र कारकप्रकरणं वा भवतु, सन्धि समास इति लघु लघु उदाहरणानि, तत्र कानि वाक्यानि सन्ति, किं शास्त्रीयवाक्यानि वा, शास्त्रीयवाक्यानि उदाहृतानि भवन्ति, परन्तु अवगमनार्थं या भाषा उपयुक्ता अस्ति सा भाषा तु सरला एव अस्ति। तर्हि तां भाषाम् आश्रित्य एव लौकिकाः जनाः सर्वेपि इमां संस्कृत नाम भाषां प्रति समायन्ते। अतः इदानीम् अहं दर्शयामि, भवत्सेव कश्चित् तत् आदौ मूलं वाक्यं पठन्ति। यतोहि वयं तथा अभ्यासं कुर्मश्चेदेव अस्माकं तत्र अनुवादः कृतः अस्ति, परन्तु तस्यापि यदि भवन्तः स्वयं विलिख्य यः कश्चित् यः वदति सः एव वारं वारं न वदेत्, सर्वेषामपि अवसरः अस्ति। अतः तद् वाक्यं पठित्वा भवन्तः अपि स्वकीयशैल्या अनुवादं कृत्वा श्रावयन्तु इति मदीया अभ्यर्थना अस्ति। इदानीं पश्यन्तु, कश्चित् पठतु इदं वाक्यम् उत्थाय। कोऽपि वा पठितुम् अर्हति? उपरितनं वाक्यं पठतु। कोऽपि सङ्कोचः मास्तु। वयं सर्वेपि इदानीं मित्रवत् आदानप्रदानं कुर्वन्तः स्मः। न सः उत्थितवान्, भवान् कृपया सः आदौ उत्थितवान्। विनये मुकुलिताञ्जलिरपि सा वाहिनी पतिः प्रतिनिविष्टमनसा पुनर्जगाद इति एतद्वाक्यमस्ति। तस्य अनुवादः भवन्तः अपि स्वयं कृत्वा श्रावयितुं शक्नुवन्ति, परन्तु अत्र दत्तमस्ति। तेन इदानीं विनय मुकुलिताञ्जलिः अपि सह वाहिनीपतिः प्रतिनिविष्टमनसा पुनः जगाद इति अस्ति। तस्य कथम् अनुवादः सरलतया करणीयम्। इदं वाक्यं यदि वयं श्रावयामः, ये संस्कृतम् अध्ययनं कर्तुम् आगच्छन्ति ते तद्दिनमेव आयान्ति, द्वितीयदिने न आगमिष्यन्ति। तर्हि इदानीं तदेव तत्र तु माधुर्यमस्ति, किञ्चित् लालित्यमस्ति, तत् सर्वम् अस्ति, परन्तु तद् गच्छता कालेन तेपि तद् ज्ञास्यन्ति। एवं नास्ति, इदानीं वयं साक्षात् एवं पाठयामश्चेत् ते कथम् अस्माकं स्वारस्यं, भाषायाः माधुर्यं, लालित्यं, छन्दः इत्यादिकं ज्ञास्यन्ति, अलङ्कारः, नाम तेषाम् आदौ अवगमः भवति, पुनः ते स्वयं पृच्छन्ति इतोपि अस्मान् बोधयन्तु भवन्तः इति। अतः तस्य
कश्चित् उपविशतु, भवान् वदतु। एषः इदं वाक्यं पठतु, तस्य अनुवादः कथं? विनयेन बद्धः अंजलिः स सेनापतिः दुराग्रहशीलतया पुनः तवान्। हाँ, एतत् सम्यक् अस्ति वा? इतोपि अन्यः कश्चित् नाम अत्र परिवर्त्य वक्तुं शक्नोति? तर्हि भवन्तः कृपया। विनयेन अंजलिं बद्ध्वा सः सेनापतिः विनयेन अंजलिं बद्ध्वा दुराग्रहशीलतया पुनः उक्तवान्। सम्यक्, तदपि उत्तमं, बहु उत्तमं। यतो यत्र अंजलि विशेषणं सेनापतेः अस्ति। एवं विनयमुखिलिताञ्जलिः अपि सः वाहनीपतिः विनयेन बद्धः। एवं सत्यं, तथा भवितुमर्हति। सम्यक् उक्तं तेन। तथा अन्यः कोऽपि अत्र किञ्चित् परिवर्त्य श्रावयितुम् इच्छति वा? विशेषणं तत्सर्वं किञ्चित् मनसि संस्थाप्य लिख्यते चेत् तस्य सुन्दरं रूपं, शुद्धं रूपं च अस्माकं पुरतः आयाति। कस्य विशेषणं किम् अस्ति, विशेष्यं पदं किं, विशेषणपदं किम् इत्यादिकं दृष्ट्वा वयं तत् कर्तुं शक्नुमः। सामान्यतया एवम् इदानीं भवन्तः कुर्वन्तः सन्ति। श्वः अहं तान्यपि वाक्यानि प्रदर्शयिष्यामि। मया किञ्चित् परिष्कारः कृतः। अग्रे गच्छामः। अन्यः कश्चित् उत्थाय कृपया श्रावयतु। कः? कोऽपि वदतु, उत्थाय पठतु वाक्यं। सा विश्वामित्रो विशिष्णिये निर्माक्षिकमासीदग्धगोचरं तेन श्रुतो फलिर्नात्युच्चो मंद एवासीत्। सम्यक्। अन्यः अधस्थं वाक्यं का पठति? सः अन्तिमः पठति। विश्वामित्रः विस्मितः अभवत्। गुहा निर्मक्षिकम् आसीत्। तेन श्रुतः ध्वनिः उच्चः न आसीत्, अपि तु मन्दः एव आसीत्। अत्र कोऽपि दोषः अस्ति वा? वाक्ये इतोपि परिवर्त्य वक्तुं शक्नोति वा कश्चित्? पश्यन्तु, विश्वामित्रः विशिष्णिये, तत्र विस्मितः अभवत्। गुहा निर्मक्षिकम् आसीत्, तत्र किमस्ति? निर्मक्षिकम् आसीत् गह्वरोदरम्। यदि वयं गह्वरोदरम् इति प्रयोगं कुर्मः, सामान्यजनानाम् अवगमनं न भवति। तर्हि तद्विषये अस्माभिः चिन्ता करणीया। तत् स्थाने किम् उचितं पदं भवति, कः शब्दः उचितः इति दृष्ट्वा सामान्यतया क्वचित् शब्दानुवादः कर्तव्यः, शब्दानुवादस्यैव प्राधान्यता। परन्तु यत्र क्लेशः भवति तत्र तु भावानुवादं प्रत्यपि वयं गन्तुं शक्नुमः। इदानीं विश्वामित्रः उपविशति, विस्मितः अभवत्। गुहा निर्मक्षिकम् आसीत्, तेन श्रुतः ध्वनिः उच्चः नासीत्, अपि तु मन्दः एव आसीत्। अत्रापि अस्मिन्नपि वाक्ये यदि वयम् इतोपि चिन्तयामः, किञ्चित् संकुचितं कर्तुमपि, नाम संकुचितम् इत्युक्ते किञ्चित् सौन्दर्यं योजयितुमपि शक्नुमः। विश्वामित्रः विस्मितः अभवत्। गुहा निर्मक्षिकम् आसीत्, तेन श्रुतः ध्वनिः उच्चः नासीत्, अपि तु मन्द एव आसीत् इति सामान्यतया अस्ति। तत्तु विचिन्त्य कोऽपि वक्तुं शक्नोति चेत् वदतु, नो चेत् अग्रे सरामः। कः पठति? सः पठतु। पुनरन्देवासिनः प्रफुल्लवदनं सानन्दं ददर्श तेन कथ्यमानमपि
तत्विधिविज्ञाय भूयोऽपि हर्ष जहर्ष सम्यक् अन्यः सः महर्षिः पुनः शिष्यस्य प्रश्नं प्रसन्नं मुखम् ओंकार पुरस्सरम् आनन्देन दृष्टवान्। शिष्यः सर्वमपि सत्यम् एव वदन् अस्ति इति ज्ञात्वा इतोपि आनन्दितः जातः। नाम हुङ्कारपुरस्सरं शुश्रूषुः महर्षिः पुनः अन्तेवासिनः प्रफुल्लवदनं सानन्दं ददर्श तेन कथ्यमानम् अखिलमपि तथ्यमिति विज्ञाय भूयः अपि जहर्ष। तत्र जहर्ष इत्यादि प्रयोगाः सन्ति। पुनः शुश्रूषुः ददर्श इत्यादि तत्र अस्माभिः जहर्ष परिवर्तनं कर्तव्यं। सामान्यतया वयं शृणुमश्चेत् अवगतिः भवति, परन्तु तस्य सरलीकरणं भवेत्। तदानीं श्रोतुमिच्छन् महर्षिः पुनः शिष्यस्य प्रसन्नं मुखं हुङ्कारपुरस्सरम् आनन्देन दृष्टवान्। शिष्यः सर्वमपि सत्यमेव वदन् अस्ति इति ज्ञात्वा इतोपि आनन्दितः जातः। अवगतम्? कोऽपि अत्र परिष्कारः भवितुमर्हति वा? हुङ्कारं कृत्वा एवम् हुङ्कारपुरस्सरम् इति शब्दः अस्ति, तस्यापि सरलीकरणं भवितुमर्हति। हुङ्कार शब्दस्यापि कश्चित् शब्दः भवति चेत् अन्विष्य भवन्तः वक्तुं शक्नुवन्ति। हुङ्कारपुरस्सरम् आनन्देन दृष्टवान् शिष्यः सर्वमपि सत्यं। पश्यन्तु किञ्चित् परिवर्तनम्। अत्र आरम्भः कथम् अस्ति? मूलवाक्ये हुङ्कारपुरस्सरम् इति आरम्भः। अनुवादे कथम् अस्ति? श्रोतुमिच्छन् महर्षिः इति अस्ति। तत्रैव अस्माभिः चिन्तनं वयं चिन्तयामः किञ्चित्। साक्षात् अनुवादे कदाचित् वाक्यस्य अन्वयः कदाचित् न भवति चेत् तदानीम् एवं करणीयं भविष्यति। कुत्र अस्ति? न तदानीं तु सत्यं नश्यति। वाक्यानि पुनः तत्र एकवाक्यता न भवति। शक्यते तत् द्रष्टव्यम्। इतोपि नाम खण्डनं कृत्वा वाक्यानि लेखनीयानि भवन्ति। अवगमः भवति इति चेत् तथा कठिनता नास्ति। प्रसन्नमुखं हुङ्कारपुरस्सरम् एनं सोत्साहम् इति वक्तुं शक्नुमः। अत्र हुङ्कारपुरस्सरम् इत्यस्य स्थाने सोत्साहम् इति वा? सोत्साहं तत्र हुङ्कारपुरस्सरं शक्यते कदाचित्, परन्तु हुङ्कारपुरस्सरम् इति हुङ्कारः इति लोके नादविशेष हुङ्कार इति शक्यते तदपि। अग्रे राहुल मिश्रा पठति। सः उत्थितवान् आसीत् पुनः सः निद्रोत्थान काल एवाद्य भगवान् वसिष्ठः समुपेष्यतीति विश्वामित्रस्य मनसि प्रतिभानम् अजनि तस्यागमन हेतुरपि विदित इति महर्षिः आनन्देन स्वं शिष्यांश्च प्रासज्जयत उपविशति। सः पठति अनुवादं। सः पठति। अद्य निद्रातः उत्थानसमये एव भगवान् वसिष्ठः आगमिष्यति
इति विश्वामित्रस्य मनसि आगतम्। तस्य आगमनस्य कारणम् अपि ज्ञातम् इति आनन्देन महर्षिः स्वशिष्यान् सज्जं कृतवान्। इदानीं पश्यन्तु, अत्र विश्वामित्रस्य मनसि आगतम् इति अस्ति। विश्वामित्रस्य मनसि विचारः आगतः इत्यपि भवितुमर्हति। एवं पुनः कारणम् अपि ज्ञातं, तस्य आगमनस्य कारणं ज्ञातवान् इत्यपि भवितुमर्हति। एवं शक्यते, परन्तु उपरि यद्वाक्यमस्ति निद्रोत्थानकाले एव अद्य भगवान् वसिष्ठः समुपोष्यति इति विश्वामित्रस्य मनसि प्रतिभानम् अजनीति उत्पन्नम् इति स्थाने अजनीति। तर्हि कः अवगन्तुं प्रभवति? अतः तत्रैव अस्माकं तत्तु अस्माकं वैदिष्यं दर्शयितुं शक्नोति सः शब्दः अजनी। तस्य आगमन हेतुरपि विदित इति महर्षिः आनन्देन स्वं शिष्यांश्च प्रासज्जयता, सज्जीकृतवान् इत्यत्र प्रासज्जयता इति। अतः एतादृशस्थानेषु एव अस्माभिः अवधानं देयम्। इदानीं तु काञ्चन वाक्यानि अग्रे मूलवाक्यम् आयाति, अनुवादः भवतः करणीयः, भवद्भिः करणीयः। अत्र मनसि किम् आगतम् इति जिज्ञासां तत्र प्रतिभानम् उक्तं। तत्रापि किमपि ज्ञानम् आगतं, विचारः आगतः इति विचारः आगतः। अत एव मया उक्तं, नाम अत्र एवं तस्य मनसि विचारः आगतः इति लेखनीयम्। तो स्पष्टता भवति। सम्यक्? कोऽपि संशयः? कः पठति? अन्ये ये न पठितारः? झटिति पृष्ठे अस्ति सः। मैक् स्वीकरोतु। न जाने त्वं श्रद्धासि वा न वेति, किंच यथार्थमिव वच्मि। महाब्राह्मण्या भगवत्या ननु तस्याः पुण्यानुग्रहेण मन्युस्तव निरगात्। मलिनं वसनं प्रक्षालितमिव तदिदं सम्पन्नम्। सम्यक्, उत्तमम्। विश्वासं करोषि वा न वा इति अहं न जानामि, तथापि यथार्थम् इदानीं वदामि। पूज्यायाः महाब्राह्मण्याः तस्याः पुण्यानुग्रहेण भवतः कोपः अपगतः किल। मलिनं वस्त्रं प्रक्षालितम् इव अभवत्। कथमस्ति? इदानीं पश्यन्तु, न जाने त्वं श्रद्धासि वा न वा इति। मम विश्वासं करोति वा अथवा मयि श्रद्धां दर्शयति वा न वा इति अहं न जानामि, किञ्च यथार्थमिह वच्मि। परन्तु भवान् विश्वसिति वा न वा? परन्तु अत्र विश्वासशब्दस्यापि अस्ति, यतोहि अग्रिमवाक्यं स्पष्टयति। किं तत्र? किञ्च यथार्थमिह वच्मि, यथार्थं वदामि, भवान् श्रद्धा दासि इति। श्रद्धास्थाने विश्वासः भवितुमर्हति वा न वा इति अग्रिमवाक्यमेव अस्मान् सूचयति, भवितुमर्हति यदा अनुवादे। एवम् अतः यथार्थमिह वच्मि, महाब्राह्मण्या भगवत्या ननु तस्याः पुण्यानुग्रहेण मन्युः तव निरगात्। मलिनं वसनं प्रक्षालितमिव तदिदं सम्पन्नम्। त्वं विश्वासं करोषि वा न वा इति अहं न जानामि, तथापि यथार्थम् इदानीं वदामि। पूज्यायाः महाब्राह्मण्याः तस्याः पुण्यानुग्रहेण भवतः कोपः अपगतः किल। मलिनं वस्त्रं प्रक्षालितमिव अभवत्। यथा मलिनं वस्त्रं, तस्य दृष्टान्तः अन्तिमवाक्यम्। एवं खलु? यथार्थं यः शब्दः स्थानवाचकः, तत्र इदानीं तदर्थं यथार्थम् इदानीं वदामि। इह इति वा? यथार्थम् इह वच्मि, यथार्थम् इदानीं वदामि। इह अत्र भवति। एवम् एवम् एवम्।
शक्यते इदानीं तादृश अत एव भवन्तः पश्यन्तु इति अहं वदामि विचारः करणीयः पश्यन्तु वाक्यद्वय पठनकाले प्रारम्भकाले अस्माकम् इदमेव रोचते एतद् न रुचिकरं भवति तत्र मनसि भावनाः आयान्ति किम् एवं किम् एतत् इति आगच्छति वाक्यद्वय पठने परन्तु कृते कार्ये सति शनैः बहु रुचिकरं भविष्यति इदं वाक्यम् एवमस्ति तथा नास्ति अवश्यं भवति किं तत्र अत्यन्तं विद्वांसः जनार्दन हेगडे महोदयः ते कथं वदन्ति कथं नाम वाक्यानि तेन साहित्यादिकं व्याकरणं सर्वं जानन्ति परन्तु अत्रापि स्वारस्यम् अस्ति इत्यत्र कोऽपि संशयः नास्ति वयम् अभ्यस्ताः न स्मः तदेव कारणम् एवं इदानीम् अत्र केवलं मूलवाक्यम् अस्ति भवन्तः लिखन्तु विलिख्य कश्चित् श्रावयेत् इदानीं कः पठति वाक्यं एषा पठति वदतु अनूह्यम् अपूर्वं कौशिकं तत्सैन्यं च जग्राह परवीर परिखात पूर्वमेव योद्धारः क्रन्दमाना निपतन्ति स्म मृत्युमुखे अवशिष्टास् न पतन्ति स्म मृत्युमुखे फुल स्टॉप मृत्युमुखे अवशिष्टास् ध्वंन बुलिमेयाः क्वापि पलायिताः अक्षि साक्षिकमेव तस्य सेना सागरः केनापि कुंभ संभवेन निकामं निपीत इव शून्यताम् अभजत् उपविश्य सम्यक् इदानीं भवन्तः विलिख्य कश्चित् एतस्य शक्नोति चेत् क्लेशः भवति अनन्तरम् अहं दर्शयिष्यामि एव कोऽपि श्रावयति चेत् वयं सफलाः चिन्ता नास्ति दोषाः भवन्ति अस्माकम् अनुवादेपि दोषाः सन्ति लिखितं वा लिखितं कः वदति संपूर्णं न वदति चेदपि चलति सः वदति वयं किमपि पृच्छन्तम् अस्ति वयं किमपि पृच्छन्तम् अस्ति पूर्वं कौशिकम् अत्र कौशिकं नाम कश्चित् नाम इति अहं गृह्णामि एवं पूर्वं कौशिकं तस्य सेनायाः जागरणं कृतवान् तत्सैन्यं च
सेनायाः जागरणं कृतवान्। जग्राह इत्यत्र किं जागरणं कृतवान् इति वा गृहीतवान् इति अर्थे खलु। सम्यक् सम्यक् प्रयासः उत्तमः। जग्राह किञ्चित् इतोपि लिखितं वा? वदतु। परिवार आघातः पूर्वमेव युद्धारः रोदमानाः पतन्ति मृत्युसमये। परवीर परिघात परिवार आघातः परिवार इति नास्ति, परवीर इति शब्दः। परवीर नाम कः? परवीराः, अस्माकं वीराः परवीराः, शत्रवः इति, एवं खलु। ये आघातः आघातजनितः सन्ति। परवीरः आघातः पूर्वमेव युद्धारः रोदमानाः पतन्ति स्म मृत्युकाले। अस्तु चलति। करोतु, उत्तमम्। इतोपि परिष्कारः अपेक्षितः, परन्तु सः उत्तमः प्रयासः। अन्यः कोऽपि? कापि वा? प्रियंका का अस्ति? प्रियंका अस्ति वा काचित्? कस्याः नाम अस्ति प्रियंका इति? भवती वा? अस्तु अस्तु, उपविश। न किमपि तद् अनुवादम् अहं दृष्टवान् अस्मात्। वदतु वदतु वदतु। कापि भीतिः अतर्क्या। कापि भीतिः अतर्क्या। अतर्क्यः इति क्लेशकरः। भवान् किञ्चित् व्युत्पन्नः अस्ति। अस्तु वदतु। समस्तम् इत्यत्र अपूर्वम् इति अन्विष्यम् इत्यत्र विशेषणं वा अनन्तरं विशेषणं वा इति अहं न जानामि। तर्हि सम्पूर्णं कौशिकं तत्सैन्यं नाम विश्वामित्रसम्बद्धं सैन्यं निगृहीतवान्। परवीरपरिघातपूर्वमेव नाम शत्रुवीराणां नाशात् पूर्वमेव युद्धारः क्रन्दमानाः सन्तः मृत्युं। क्रन्दमाना इत्यत्र अन्यः शब्दः रुदमानाः। रोदमानः मृत्युमुखं प्रविशन्ति अथवा प्राविशन्। प्राविशन्ति मास्तु, प्रविशन्ति इत्येव। अवशिष्टाः केचन अङ्गुलीयण्याः केचन पलायिताः। अक्षिसाक्षिकमेव नाम नेत्र सम्मुखमेव तस्य कौशिकस्य सेनासागरः केनापि कुम्भसवेन अक्ष्णोः पुरतः एव इत्यपि पुरतः इत्यपि शक्यते। कुम्भसम्भवेन निकामं निपीतः इव शून्यताम् अभत्। तस्य विश्वामित्रस्य सेनासागरः केनापि कुम्भसम्भवेन नाम कुम्भसम्भवः अत्र विश्वामित्रः। अस्तु, भवान् अनन्तरं तत् विलिख्यापि मह्यं दर्शयति। अस्तु, कोऽपि अग्रे गच्छामः, पश्यामः वा? राहुल वदति। चिन्ता नास्ति। भयं किमपि गुप्तम् अपूर्वं विश्वामित्रं तत्सैन्यं गृहीतवान्। शत्रुघातं प्रथममेव युद्धारः शत्रुघातं प्रथममेव इति भवति वा? शत्रुघातात् पूर्वमेव इति भवेत्। शत्रुघातात् पूर्वमेव युद्धारः कालमुखे क्रन्दनं कुर्वाणः अपतत्। अस्तु, शेषाः अङ्गुलिनेया कुत्रापि पलायनं कृताः। कुत्रापि पलायनं कृताः इति न भवति। पलायनं कृतवन्तः, पलायनम् अकुर्वन् एवं तत्र। अस्तु, इदानीं लट् लकारः वा लङ् लकारः वा अथवा प्रत्ययानाम् उपयोगं कृत्वा गतवान् गतवती मार्गत्रयं नाम लट् लकारस्य प्रयोगः अथवा गतवान् गतवती इति प्रत्यय प्रयोगः
नो चेत् तृतीय उपायः लङ् लकारः नाम भूतकालार्थे कर्तव्यः। कर्मणि कदाचित् अस्माकम् एवमपि भवति, कर्मणि कुत्रचित् कर्मणि प्रयोगः सरलः भवति, कुत्रचित् कर्तरि प्रयोगः सरलः भवति मध्ये मध्ये वाक्यः। अत एव तत्रापि भानं जातं। कोऽपि इतोपि श्रावयत् अन्तिमम् अवशिष्टमस्ति। अक्षिसाक्षितं नाम अक्षरः पूर्वं नाम नेत्रसदृशे ये समवेताः सन्ति, नेत्रसम्मुखे ये नेत्रसम्मुखे ये सन्ति तेषां सेनसागरः केन कुम्भसदृशेन नाम कुम्भसदृशजनैः केनचित् जनेन कस्यचित् जनेन तेषां कस्यचित् जनेन तेषां सेनानां नाम हननं कृतवान्। नाम तेषां शत्रुजनानां जखान् नाम हननं कृत्वा शून्यताम् अवगतम्। नाम तेषाम् इदानीं किमपि रिक्तं स्थानं किमपि नास्ति, सर्वं रिक्तमेव अस्ति। सर्वेषां हननम्। अस्तु अस्तु, इतोपि किञ्चित् परिष्कारः अपेक्षितः। उत्तमं। तत्र तदेव राहुल प्रत्यक्षिणः अन्तिमं प्रत्यक्षिणः एव तस्य सेनार्णवः केनापि अगस्त्येन प्रकामं चिरुकीकृत इव अस्तु, सम्यक्। परन्तु तत्र शब्दानां तदेव भवान् प्रयासं करोति, उत्तमः प्रयासः। परन्तु अस्माकम् उद्देश्यं किं? सरलता। तत्र किमस्ति? अर्णवः चुलिकीकृत्य एतादृशाः शब्दाः न भवेयुः इति। अस्तु, उत्तमम्। अस्तु, वयं पश्यामः अस्य अनुवादं। पश्यन्तु। अनूह्यम् अपूर्वं किमपि भयं कौशिकं तस्य सैन्यं च गृहीतवत् शत्रुसैन्यस्य वीरसैनिकानाम् आघाततः। आघातात् इति तः प्रयोगः तत्र सम्यक् इति उक्तं। पूर्वमेव योद्धारः क्रन्दनं कुर्वन्तः मृत्युमुखे पतन्ति स्म। अंगुलिगणनीयाः अवशिष्टाः तु कुत्रचित् पलायिताः। नेत्रयोः पुरतः एव तस्य सेनासागरः केन अर्णवः इति उक्तवान् सः। तत्र सागरः समुद्रः इति लोकप्रसिद्धः शब्दः। अतः तेषां नाम सेनासागरः केनापि अगस्त्येन निपीतमिव शून्यतां प्राप्तवान्। सम्यक् अस्ति। एवं प्रयासः कर्तव्यः। नाम एकवारं नागच्छति, तत्तु सत्यं। 5 वारं वा प्रयासं कुर्मश्चेत् एतादृशं रूपं कदाचित् भवितुमर्हति। भवताम् अस्माकमपि तथैव भवति। अग्रिमवाक्यं पश्यामः। कः पठतु? एकः। समयः न्यूनः अस्ति, वाक्यानि बहूनि सन्ति। न कः न यः न पठितवान् सः पठेत्। सः पठतु। तदा मुनिदत्तो जगाद नहि समिभक्तो अस्मि सम्यक् अयमत्र भागो मेनकायाः भवताम् अयम् अपरः इति विभक्तुमुद्ययोः। तदा प्रमुदिता अमृतान् धशः अच्छय्य भवतु भवस्तपः शशाशिरे नितरां मुमुदे मेनका पृष्ठतः कोऽपि प्राक्कल्पीयो जरठस्तु कल्पान्तरयवनिकाः प्रक्षिपन्नागत इव सिद्धं साध्याय कल्पते इति जगर्ज। अग्रिम अनुवादवाक्यं ज्ञातुम् इदं लिखन्तु झटिति। लिखन्ति चेदेव तस्य अवगमः भवति। इदानीम् अग्रिम अस्य एव अनुवादः। यदा अनुवादं दर्शयामि चेत् भवन्तः कंपेर् कर्तुं झटिति लिखन्तु। न इदं लिखन्ति चेत्
हाँ मूलं लिखन्ति चेत् अनुवादं दर्शयामि चेत् तदपि लिखितुं शक्नुवन्ति लेखितुं परन्तु इदम् आदौ लिखन्तु पश्यन्तु इदं कथमस्ति मुनिरसौ जगाद कथितवान् उक्तवान् इत्यत्र नहि नहि संविभक्तोऽस्मि सम्यक् अयमत्र भागो मेनकायाः भवताम् अयम् अपरः इति विभक्तुम् उद्ययौ तदा प्रमुदिता अमृतान्धसः अमृतान्धसः नाम अमरकोशे अस्ति देवाः अक्षय्यं भवतु भवतः तपः इति आशशासिरे आशीर्वादं प्रदत्तवन्तः इत्यत्र किमस्ति इति आशशासिरे नितरां मुमुदे मेनका अत्यन्तं सन्तुष्टवती सा अत्यन्तं प्रसन्ना सञ्जाता सा इत्यत्र इदं नाम वाक्यं पुनः पृष्ठतः कोऽपि प्राक्कल्पीयो जठरस्तु जठरः इति प्रयोगः कल्पान्तरयवनिकाः प्रक्षिपन्नागतः इव सिद्धं साध्याय कल्पते इति नाम जगर्ज सिद्धं साध्याय कल्पते इति आभाणकम् यत् सिद्धं भवति तत् भविष्यस्य कृते साधनं भवति एवं खलु लिखितम् जातं खलु अग्रे अस्य अनुवादं पश्यामः यतोहि समयः नास्ति भवन्तः चिन्तने एव समयः गच्छति अतः चिन्तनं कुर्वन्तः भवन्तु पश्यन्तु तदा एषः यतोहि एतदर्थम् अहम् उक्तवान् तद् आदौ लिखन्तु इति द्रष्टुं तदा एषः मुनिः उक्तवान् नहि नहि अहं सम्यक् विभजनं कृतवान् एषः भागः मेनकायाः अपरः भागः भवताम् इति विभागं कर्तुम् उद्युक्तः जातः तदा देवताः आनन्दिताः अभवन् भवतः तपः अक्षय्यं भवतु तपःशब्दः तपः नपुंसके तपः अक्षय्यं भवतु इति द्वितीय एकवचनेपि तपः इत्येव भवति केचन लिखन्ति तपम् इति बहुत्र अस्माभिः अवलोक्यते मनम् एवं लिखन्ति मनं तपम् इति तत् मनसि स्थापनीयं भवतः तपः अक्षय्यं भवतु इति ते आशिषः दत्तवन्तः ते नाम तव कृते ते इत्यपि तत्र क्लेशः भवति कदाचित् अवगमने आशिषः दत्तवन्तः मेनका बहु सन्तुष्टा अभवत् अत्यन्तं सन्तुष्टा सञ्जाता इत्यपि लिखितुं शक्यते पृष्ठतः कोऽपि पूर्वकल्पस्य अतिवृद्धः जठरः इति शब्दः अस्ति किं जरठः जठरः न जरठः इति तस्य वृद्धः इति अतिवृद्धः कल्पान्तरस्य यवनिकाः प्रक्षिपन् न आगतः इव सिद्धं साध्याय कल्पते इति गर्जनं कृतवान् जातम् एवं नाम वयमपि कदाचित् गद्यादिकं पठामः परीक्षायां प्रश्नः भवति स्वभाषया लिखतु तत्र कश्चन अंशः अस्ति ग्रन्थे कथं लिखामः इदानीं कदाचित् किं भवति गद्यांशं कण्ठस्य कुर्मः तत्तु यथावत् लेखनम् एवं खलु स्वभाषया लेखनम् इत्यस्य का अर्थः स्वभाषया इत्युक्ते
तत्र यानि पदानि सन्ति तेषां पदानां संगृहीतार्थः यः अस्ति वाक्यानां सः अर्थः मनसि संस्थापनीयः तमर्थं मनसि संस्थाप्य स्वकीयशब्दैः तत्र भावः प्रदर्शनीयः इति तदानीम् एवं लेखनीयम् आपतति एवं खलु अग्रे कश्चित् पठतु झटिति प्राञ्जलि जैन पठति वा पठतु सुधांशुरभ्येति समीपवर्तिनि सायं संध्येति वदन्तीव भाति दीर्घा छाया कथि अपगत निज दौष्ट्या शिष्ट प्रिया इव जना परित्यक्त प्रेक्ष्यास्तपन किरणाः सम्प्रति लोकप्रियाः प्रायेण गृहगुप्तानपि बहिरागन्तीव भान्ति आश्रम परिसरेषु खगमृगपाली विस्तृत मध्याह्नतापखेदा सर्पति परितः सहर्षम् पश्यन्तु अस्माकं कृते एव तस्य सर्वो भावः अवगमयुक्तः नास्ति इत्युक्ते कठिनता अस्ति तदर्थं वयं कथं व्याख्यां पश्यामः टीकां पश्यामः हिंदी भाषायाम् आदौ एव मनः गच्छति इदानीं किं भवति किमर्थम् अनुवादं पठन्ति नाम व्याख्यादिकं पठन्ति एतादृश अंशः नाम परिच्छेदः यत्र आयाति ये संस्कृतं वयमेव सम्यक् अवगन्तुं न शक्यते किं झटित्येव अधः हिंदी अस्ति वा न वा इति पश्यन्ति हिंदी भाषायाम् अस्ति वा न वा इति पश्यन्ति तदेव सरलतया भवति तर्हि ते भावं संगृह्य अग्रे सरन्ति अनुवादं पश्यामः वा लिखन्तः सन्ति गच्छामः पूर्वस्यां दिशि पूर्णिमायाः चन्द्रः उदितः अतिदीर्घः छायासमूहः छायागुच्छः एवं समूहः एवं सायं संध्या समीपकाले अस्ति इति वदन् इव भाति स्म दुष्टतां परित्यक्तवन्तः दुष्टाः यथा शिष्टानां प्रियाः भवन्ति तथा तीक्ष्ण तारहिताः सूर्यकिरणाः इदानीं लोकप्रियाः जाताः ते गृहाणाम् अन्तः विद्यमानान् अपि बहिः आह्वयन्तः इव दृश्यन्ते आश्रम परिसरेषु पक्षिणां मृगाणां च पंक्तिः मध्याह्नतापस्य खेदं विस्मृत्य सहर्षं परितः भ्रमति स्म एवं तस्य सारः एवं खलु किञ्चित् क्लेशः भवति झटिति अस्माकं पश्यन्तु बहु चिन्तनं कृत्वा एव वयं सम्पादयामः एवं झटिति न भवति परन्तु प्रयासः कृतश्चेत् अवश्यं तद्रूपम् आयात्येव अत्रापि सरलतापि अस्ति सम्यगेव अस्ति तथा बहु वाक्यानि जातानि इत्यपि नास्ति अस्तु अग्रे पठतु कोऽपि झटिति अन्यः यः न पठितवान् सः पठतु सः भवतु अग्रिम वाक्यं भवान् यदा यदा पिपासार्दितस्तदा तदा प्राणानुसन्धान पुरस्सरं उर्मयस्ता निर्बध्नाति पुनश्च प्रत्यहम् उदकस्पर्शार्थं यदा प्रीति भगवतीं भागीरथीं तदा मन्त्रितं उन्नपयः सेवति एवं पीतमुदकं
स्वयमन्निपूय प्राणसन्तर्पणं विदधाति। एतत्तु अस्माकं शरीरे प्राणः अपानः व्यानः उदानः समानः वायवः भवन्ति खलु, तेषां कार्यविषये उल्लेखः अत्र अस्मिन् परिच्छेदे मम अस्ति। बहु कठिनं नास्ति, अवगन्तुं शक्नुमः। तस्य यदा यदा बुभुक्षाबाधा स्यात् तदा तदा सः प्राणरक्षणस्य पुरस्सरं तान् तरङ्गान् इति लिखितवान्, तत्र कश्चन शब्दः आसीत्, तदर्थं तरङ्गान् निबध्नाति। नाम निबध्नाति इत्युक्ते यदा बुभुक्षा भवति चेत् अस्माकम् उदरे तरङ्गाः बुभुक्षया तरङ्गाः उत्पद्यन्ते मम इति वदामः खलु, तदेव स एव अर्थः, तरङ्गान् निबध्नाति नाम कंट्रोल करोति इत्यस्मिन् अर्थे। पुनः प्रतिदिनं स्नानार्थं यदा भागीरथीं प्रति गच्छति तदा अभिमन्त्रितं पुण्यजलं पिबति, एवं पीतं जलं स्वयं अन्नं भूत्वा प्राणान् रक्षति। अवगतम्? किमस्ति? पिपासार्दितः इत्यपि अत्र कुत्र स्यात् तर्हि? कथं परिवर्तनं वदतु? बुभुक्षायाः पिपासायाश्च बाधा स्यात्। सम्यक्, बुभुक्षा बाधा इति अस्ति। पिपासा, बुभुक्षा पिपासया बाधितः अथवा बुभुक्षा, तर्हि बुभुक्षा पिपासाभ्यां द्वितीय न प्रयोक्तव्ये खलु, अतः तद् मनसि संस्थाप्य अत्र बुभुक्षया पिपासया च बाधितः इत्यपि साधु। सम्यक् अवगतम्? अग्रे गच्छामः। इदानीम् अस्तु, मया प्राणापानविषये अत्र अस्ति, तत्तु मम मनसि आगतं, तत् पूर्वमेव उक्तवान्, ममेव भ्रमः जातः, भवता वक्तव्यम् आचार्य महोदय, अत्र अयं विषयः नास्ति। अस्तु, अत्र तदेव मम मनसि आगतः। अस्तु, कः पठति? अयं अयमसौ व्यानदेवः देहाद्यन्तं संव्याप्य धरणिधर एव गात्रं विभर्ति, अनेनैवोष्णता बहुशः परिपालिता, यं यं भागमयं कायाज्जहाति स भागस्पुषारशीतलो भूत्वा व्यापारशून्यतां भजति। अयमत्रानपानदेवः जीवानां कलेवरेषु वर्तमानाः सकला अपि विसर्जनक्रिया अस्याधीनाः। स्थगिते सत्यस्मिन् निजव्यापारे तदनुक्षणमेव मृत्युपाशो बध्नाति जीविनम्। सम्यक्। नाम अयं परिच्छेदः, एनं परिच्छेदं प्रथमवारं पठामश्चेत् प्रायः अधिकांशः अवगतो भवति, द्वितीयवारं पठामश्चेत् सम्पूर्णतया अवगतं, तथा कठिनता अत्र नास्ति। एवं खलु, पूर्वपरिच्छेदः यथा आसन्, जरठः इत्यादि, जग्राः इत्यादीनि पदानि अत्र न सन्ति इति कृत्वा सरलता अस्ति, परन्तु तथापि इतोपि सारल्यम् अस्य भवितुमर्हति। तत् कथं पश्यामः। एष तु व्यानदेवः देहे सर्वत्र व्याप्य, पर्वते एव, तत्र असाधु अस्ति, पर्वते एव नास्ति, तत्र किमस्ति? धरणीधरः, राजा, राजा एव अन्वयः भवति। अत्र व्याप्य पर्वतः, तत्र राजा, पर्वतस्थाने राजा इव शरीरं रक्षति। कः? व्यानः अस्माकम् उदरे स्थित्वा राजा यथा अस्मान् संरक्षति बहिः, तद्वत् सः अन्तः स्थित्वा अस्माकं पोषणं कृत्वा रक्षति इत्यस्मिन् अर्थे। एतेन शरीरस्य उष्णता रक्षिता भवति। व्यानः, व्यानो नाम अस्ति खलु पञ्चवायूनां स्थानविशेषः, सर्वव्याप्यः व्यानः, विश्वगमनवान् व्यानः इत्यस्ति। विश्वगमनवान् नाम सर्वासु दिक्षु, नाम शरीरे प्रवर्तते इति, नाम सञ्चरति इत्यर्थः। एवम् अत एव उच्यते व्याप्यः इति, नाम एतेन शरीरस्य उष्णता रक्षिता भवति। यं यं भागं परित्यज्य एषः शरीरात् निर्गच्छति, शरीर सर्वव्यापी अस्ति सः,
यं भागं शरीरस्थं यं भागं परित्यज्य एषः गच्छति तदा सः भागः शीतलः भूत्वा क्रियाशून्यः भवति। एषः पुनः तज्जातम् अग्रे अपानदेवस्य तस्य परिचयः अयं परिचयः अस्ति। एषः खलु अपानदेवः जीवानां शरीरस्य सर्वाः अपि विसर्जनक्रियाः एतस्य अधीनाः। एतस्य क्रियाः यदा स्थगिताः भवन्ति तदा झटिति मृत्युपाशः जीवं बध्नाति। यदि अस्माकं शरीरे मलमूत्रादीनां विसर्जनं न भवति, स्वेदादि गमनं न भवति चेत् कथं जीवनं भवितुं नार्हति। अस्तु अग्रिमं वाक्यं पठतु कोऽपि झटिति, समयः नास्ति। यः न पठितवान् सः उत्थाय पठेत्। 5 निमेषाः सन्ति, अतः वाक्यद्वयं पठतु सम्यक्। प्रहृष्टः सः पुण्योदकां नर्मदामुपेत्य तत्र तीरे क्वापि निजोटजं रचयामास। दक्षिणोत्तरयोः प्रान्तयोर्मध्ये देवैरेव कल्पित इव दुर्गमप्राकारः पर्वतो बभ्राज विन्ध्यः। अस्य शिखरिणः सारस्रवन्तीव रेवा रेजे। अत्र पश्यन्तु, निजोटजम् इति कश्चन शब्दः। पुनः क्रियापदेषु अपि पश्यन्तु, रेवे रेजे रेजे इति अस्ति अन्तिमवाक्यं। पुनः कुत्र अस्ति? बभ्राज प्रकाशितवान् नाम इति एवं शब्दाः सन्ति। तेषाम् अस्माभिः सरलीकरणं कर्तव्यं। तदा एव यः नाम प्राथमिकस्तरे भवति सः सुलभतया अवगन्तुं प्रभवति। एवं खलु? तर्हि तस्य अनुवादं पश्यामः। कः पठति? एकः उत्थाय पठतु अस्य अनुवादस्य। झटिति एषः पठतु। प्रहृष्टः सः पुण्यकार्याः नर्मदायाः तीरं गत्वा तत्र कुत्रचित् स्वस्य कुटीरं निर्मितवान्। दक्षिणोत्तरयोः प्रान्तयोः मध्ये देवैः एव कल्पितः दुर्गम प्राकारः इव विन्ध्यपर्वतः अस्ति। एतस्य पर्वतस्य सारप्रवाहः इव नर्मदा प्रकाशमानः अस्ति। एवं खलु? पश्यन्तु, अत्र कुटीरम् इति अस्ति। कः शब्दः तत्र मूले अस्ति? निजकूटजम् निजोटजम् इति किमपि एकः शब्दः अस्ति। तस्य अर्थः किमस्ति? कुटीरम् इति। एवं खलु? तादृशस्थानेषु उपविशतु उत्तमम्। रेजे इत्यत्र किमस्ति? प्रकाशमान अस्ति। एवमेव एकं वाक्यम् अन्ते। किं बभ्राज कुत्र अस्ति तत्? बभ्राज नाम सः प्रकाशमान अस्ति इत्यस्मिन् अर्थे। बभ्राज प्रकाश नाम सः पर्वतः तत्र विराजमानः अस्ति, सुशोभते इत्यस्मिन् अर्थे। विराजमान बभ्राज इत्यस्मिन् अर्थे। अग्रे अस्तु अस्तु। एतावत् कालं सावधानतया भवन्तः श्रुतवन्तः। मम कृतेपि अमुम् अवसरं कल्पितवत्यः आचार्येभ्यः सर्वेभ्यो प्रणामाञ्जलिं वितीर्य धन्यवादाः।